स्थितुसश्चातन्त्रैः सकलमपि सन्धाय भुवनम् स्थितत् सत् सत् सिद्धि प्रसव परतन्त्रैः पशुपतिः पुनस्तन्विर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलमवातीतरदितम् शिवसिक्ति कामः क्षितिरतरविशीत किरणः स्मरो हंसश्चक्रः तदनु च परामारहरयः अमीफुल्लेखापिः त्रिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि योनिम् यमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षबलयाः शिवाग्नौ जुह्वन्तः सुरभिकृतधाराहु हुति सतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानम् मन्ये भगवति नवात्मानमनघम् अतः शेषस्येषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वाम् समरसपरानन्दपरयोः मनस्त्वम् मरुदसि मरुत्सारधिरसि मापस्त्वम् भूमिः त्वयि पर्णतायाम् न हि परम् त्वमेव स्वात्मानम् परिणमयितुम् विश्ववपुषा वपुषा चिदानन्दाकारम् शिवयुवति भावेन भिवृशे तवाज्ञाचक्रस्तम् परं शम्भुं वन्दे परिमिलित परचित यमाराध्यन् भक्त्या रविशि सुची नाम विषये निरालोके लोके निवसति भालोकभुवने विशुद्धौते विशुद्ध शुद्धस्फटिकविशधं व्योमजनकम् ेवे देवीम् अपि शिव समानं व्यवसिताम् ययोकान्त्या या यान्त्याः सारूप्य सरणेः विधूतां तद्वान्त विलसति चकोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजेऽहंस सद्वन्द्वम् किमपि महतां मानस यदा लापादष्टादश गुणित विद्यापरिणतिः यदा दत्ते तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं ताम् च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारम् रचयति तटित्वन्तुम् शक्य स्फुरन्ना न रत्नभरणभरिणद्रेन्द्रधनुषम् तव श्यामम् मेघम् कमपि मणिपूरैकशरणम् निषेवे वर्षन्तम् हरमिहिरतप्तम् त्रिभुवनम् <laughs>